तर्हि अपादानवृत्तिव्यापारः कः वर्तते? अस्मात् देवदत्तः पतति मध्ये व्यवधानमागतमासीत्, अतएव अपादानवृत्तिव्यापारः कः वर्तते? देवदत्तः अस्मात् पतति इति अश्ववृत्तिव्यापारः त्रासरूपव्यापारः। अयम् अश्वः अत्यन्तं त्रासयुक्तः, संत्रस्तः। तर्हि त्रासव्यापारः, त्रासव्यापारः यः अश्वे वर्तते तद्वृत्तिव्यापारस्य स्वातन्त्र्येण विवक्षा क्रियते। तदा किम् अस्वात् पतति इत्येतदर्थकं वाक्यम् अश्वः पतति वाक्यं साधु न वा इति विचारः विचार्यताम्। यथा काष्ठानि पचन्ति, अस्थाली पचति, देवदत्तः पचति, तदवत् विप्रायगां ददाति इत्यत्र विप्रः ददाति, अश्वात् पतति इत्यत्र अश्वः पतति। एतानि वाक्यानि किं यथा काष्ठानि पचन्ति साधु तदा विप्रः ददाति इत्येतदर्थकं वाक्यं साधु न वा? अश्वात् पतति इत्यत्र अश्ववृत्तिव्यापारस्य स्वातन्त्र्येण विवक्षायां सत्याम् अश्वः पतति इत्याकारकं वाक्यं साधु न वा इति भवतां पक्षे तत्र विचारम् उपस्थापयितुम् अहं तावत् प्रयते। तर्हि इदानीम् एतस्मिन् विषये अहम् एकां कथां श्रावयामि। गुरुचरणैः किमुक्तं, ग्रन्थे च किमुक्तम्। एतस्मिन् विषये गुरुचरणैः उक्तं क्रीधातु घटितं यत्कारकं तद्वृत्तिव्यापारस्यैव स्वातन्त्र्येण विवक्षा भवति। ध्येयं किं लक्षणं गुरुचरणैः कृतं? क्रीधातु घटितं यज्जत्कारकं तद्वृत्तिव्यापारस्य केवलं स्वातन्त्र्येण विवक्षा। यत्कारकं क्रीधातु घटितं नास्ति तद्वृत्तिव्यापारस्य कदाचिदपि त्रिष्वपि कालेषु स्वातन्त्र्येण विवक्षा कर्तुम् अशक्या। अपादानकारकं क्रीधातु घटितं नास्ति, संप्रदानकारकं क्रीधातु घटितं नास्ति। अतः संप्रदान अपादान कारक वृत्ति व्यापारस्य त्रिष्वपि कालेषु स्वातन्त्र्येण विवक्षा न भवति। अतएव विप्राय गाम ददाति इत्येतदर्थके विप्रः ददाति गाम इति वाक्यं न भवति, असाधु इदं वाक्यं। यतोहि गुरुचरणैः उक्तं मिश्र महाभागैः अस्माकं तावत् शुभचिन्तकैः उक्तं क्रीधातु घटितं यज्जत् कारकं तदेव कारकं तदकारक वृत्ति व्यापारस्य स्वातन्त्र्येण विवक्षा इति गुरुचरणानाम् अनुभवः। किन्तु ग्रन्थे किमागतम्? अस्मिन् शेखर ग्रन्थे, प्रौढ मनोरमा ग्रन्थे टीकासु च किमागतम् एतस्मिन् विषये? आधुनिकैः आचार्यैः किं चिन्तितम् एतस्मिन् विषये? नागेशोत्तरम् अनेके आत्मानं वैयाकरण मन्यमानाः बहवः सन्ति। आत्मानं यः वैयाकरणं मन्यते एवं भूताः नागेशोत्तरम् अनेके कोलाहलं कुर्वन्तः वैयाकरणाः भवन्ति। ते इदानीं किं कथयन्ति? तर्हि सर्वं संकलय्य अहं भवतां पुरतः उपस्थापयामि। नागेशभट्टः कथयति यत् कारकवृत्तिव्यापारः धातुवाच्यः। नागेशस्य उत्तरं किमस्ति? गुरुणा गुरुचरणैः किम् उत्तरं दत्तं? क्रीधातु घटितं यज्जत्कारकं तत्कारकवृत्तिव्यापारस्य स्वातन्त्र्येण विवक्षा। अपादान संप्रदानिति कारकं क्रीधातु घटितं नास्ति, अतः तद्वृत्तिव्यापारस्य त्रिष्वपि कालेषु स्वातन्त्र्येण विवक्षा न भवति इति श्रीमतां मिश्र महाभागानां गुरुचरणानाम् अयमाशयः। ये सम्प्रति असन्नपि सन्ति असन्तोपि सन्ति इदानीं वारं वारं मां प्रेरयन्ति। किञ्च ग्रन्थे किमागतम्? ग्रन्थकारः नागेशभट्टः कथयति यत् कारकवृत्तिव्यापारः धातुवाच्यः। देवदत्तः काष्ठैः स्थाल्यां तण्डुलं पचति तस्मिन् वाक्ये स्वस्मिन् समावेशन रूप स्थाली वृत्ति यः व्यापारः सः व्यापारः पच धातुवाच्यः। ज्वलन रूप व्यापारः यः काष्ठवृत्तिव्यापारः सः व्यापारः पच धातुवाच्यः। अतएव तत्कारकवृत्तिव्यापारस्य स्वातन्त्र्येण विवक्षा भवति। किन्तु विप्रायगाम ददाति यत्र यः विप्रवृत्ति व्यापारः प्रेरणा रूप व्यापारः प्रयोजक वृत्ति व्यापारः प्रेषणा रूप व्यापारः सः व्यापारः दा धातुवाच्यः नास्ति। अतः विप्रवृत्ति व्यापारः धातुवाच्यः प्रयुक्त धातुवाच्यः नास्ति। अतः धातुवाच्यभावात् तस्य किञ्च
विप्रवृत्ति व्यापारः यह प्रेषणारूप व्यापारः सह व्यापारः दा धातुवाच्यः नास्ति। अतएव धातुवाच्याभावा वाच्यत्वाभावात् विप्रवृत्ति व्यापारस्य स्वातन्त्र्येण विवक्षा कर्तुम् अशक्या इति नागेशस्य अभिप्रायः। किंच अस्वात् पतति इति वाक्ये अश्ववृत्तिः यः व्यापारः त्रासादि व्यापारः यतः अयम् अश्वः अत्यन्तं भीतः अतएव देवदत्तः एतस्मात् पतति अस्खलितश्च एवञ्च अश्ववृत्तिः यः व्यापारः त्रासादि व्यापारः सः व्यापारः कदाचिदपि पत धातु वाच्यः नास्ति। अतः धातु वाच्यत्वाभावात् धातु अवाच्यत्वात् अपादान वृत्ति व्यापारस्य त्रिस्वपि कालेषु स्वातन्त्र्येण विवक्षा न भवति। अतः इति ग्रंथकारस्य इदं तात्पर्यं। धातु यत् कारक वृत्ति व्यापारः धातुवाच्यः तत् कारक वृत्ति तदेव कारक वृत्ति व्यापारस्य स्वातन्त्र्येण विवक्षा। यदि धातुवाच्यः तत् कारक वृत्ति व्यापारः नास्ति तदा तस्य व्यापारस्य त्रिस्वपि कालेषु स्वातन्त्र्येण विवक्षा कर्तुम् अशक्या इति एतस्य नागेशभट्टस्य अभिप्रायः। तत्र न लिखितं क्वचिदपि नागेशभट्टेन क्री धातु घटित कारकस्य किन्तु गुरुचरणैः कीदृशम् अनुभूतं। क्री धातु घटितं यत् कारकं तत् कारक वृत्ति व्यापारस्य इति गुरुचरणानां पृथक् सिद्धान्तः स्वान्तः सुखायतैरुक्तम्। महान् अनुभवः तेषाम् आसीत्। एवञ्च नागेशोत्तरम् आधुनिका वैया शाब्दिकम आत्मानं शाब्दिकम मन्यमाना एवं भूता असदाचारिणः तथा भूता सन्ति ते केवलम आत्मानं प्रशंसयन्ति ते कथयन्ति संप्रदानं कारकम एव नास्ति अपादानं कारकम एव नास्ति। तेषाम् उत्तरं द्रष्टव्यम्। कारक वृत्ति व्यापारस्य स्वातन्त्र्येण विवक्षा तैर आधुनिकैः आधुनिकाचार्यैः उच्यते संप्रदानं कारकं नास्ति क्री धातु घटिताभावात् अपादानं कारकं नास्ति क्री धातु घटितत्वाभावात्। एतादृशं सर्वथा प्रसंगरहितं संदर्भ विरुद्धं ग्रंथ विरुद्धं एतेषां मतम् आधुनिकाचार्याणां वर्तते। सर्वथा त्याज्यं जैः सम्यक्तया ग्रंथः परिष्कारः नैव अभ्यसितः नैव अधीतः। एतेषाम् आचार्याणां मतं प्रयागे यथा अस्माभिः उत्सर्जनं क्रियते तदवत् एतादृशानाम् आचार्याणां मतं सर्वथा त्याज्यं वर्तते न ग्राह्यं ग्रंथ विरुद्धत्वात्। अतः क्वचिदपि कैश्चित् अस्माकं पारंपरिकैः आचार्यैः गुरुभिश्च न केनापि उक्तं संप्रदानं न कारकम् अपादानं न कारकम्। स्वयमेव कारकादत्त श्रुतयोर आशिषि इत्यस्मिन् सूत्रे सूत्र व्याख्यावसरे भगवत्पादैः महाभाष्यकारैः उच्यते कारक शब्दः स्वर्यते स्वर्यते इत्यर्थः स्वरितेन अधिकारः सूत्रं गच्छति। तर्हि अधिकं किमपि कार्यं तत्र भवति किं भवति कारकाधिकारोक्तं षट्कं ग्राह्यम् इति न भाष्यस्य तात्पर्यम्। कारकाधिकारोक्तं षट्कं षट्कम् इत्यस्य अर्थः षट्कारकाणि। तर्हि महाभाष्यकारः स्वयमेव एवम् उच्यते प्रदीपकारे उच्यते ग्रंथकारेश्च उच्यते कारकाधिकारोक्त षट्कं ग्राह्यम् इति षट्कारकाणि गृहीतव्यानि। कथम एते आधुनिका पंडितं मन्यमानाः एते आचार्याः एवं ब्रुवति यत् अपादानं न कारकं संप्रदानं न कारकं सर्वथा ग्रंथ संदर्भ हानि ग्रंथ संदर्भ विरुद्धा। अतः एते सर्वथा त्याज्याः अन्यथा पारंपरिक शास्त्राणां संरक्षणं भवितुं नार्हति। अतः मया इदानीं सन्निहित संप्रदाने क्रियाजनकत्वम् आगतम् किन्तु असन्निहित संप्रदानं यद् वर्तते इदानीं मत्पार्श्वे संप्रदानम् असन्निहितं नास्ति। कस्मै देयम् मह्यं देयम् इत्याकारक कथनाचार्यः इत्याकारक कश्चित् आचार्यः पुरोहितः नास्ति यः मां प्रेरयतु येन अहं किमपि दानं कुर्याम् एतावता। तर्हि असन्निहित संप्रदान स्थले कथं क्रिया जनकत्वरूपं कारकत्वम् आगमिष्यति। यतोहि अवश्यं पूर्ववर्ती पदार्थः तत्र संप्रदानभूतः पदार्थः नास्ति। तदा ग्रंथकारः कथयति इदानीं यः दाता वर्तते
तस्य धातुः संप्रदान विषयकं ज्ञानं वर्तते। यदि संप्रदान विषयकं ज्ञानं न स्यात् तदा सह दाता दानं न कुर्यात्। अतः संप्रदान विषयकस्य ज्ञानस्य धातुः यद्दानं तद्दानाव्यवहितोत्तरं नियत पूर्वं नियतिं तावत् संप्रदानं ज्ञानं वर्तते। तर्हि ज्ञाने संप्रदान विषयके ज्ञाने संप्रदान विषयकं ज्ञानं यद् धातृसमवेतं धातुः समवायेन संबद्धं तर्हि धातृसमवेतं संप्रदान विषयकं ज्ञानमेव इदानीं प्रयोजयति दानाय। अतः दानक्रियाजनकत्वं धातृसमवेत संप्रदान विषयके ज्ञाने वर्तते ज्ञानस्य नियत पूर्ववर्तित्वात्। तर्हि ज्ञाने यत् क्रियाजनकत्व रूप कारकत्वं ज्ञाने वर्तते तद ज्ञाने क्रियाजनकत्व रूप कारकत्वं यद् ज्ञाने तद् ज्ञाने क्रियाजनकत्व रूप कारकत्वस्य आरोपः क्रियते विषयिणी ज्ञाने ज्ञान रूपे विषयिणी यदि जनकत्वं वर्तते क्रियाजनकत्वं कारकत्वं तो तद् विषये आरोप्यते इति। अतः असन्निहित संप्रदानेपि आरोप्यते यतो हि असन्निहित संप्रदान विषयके ज्ञाने क्रियाजनकत्वस्य सत्वात्। इदमेव उत्तरं लिखति नागेश भट्टः। अवलोकयन्तु सर्वे। असन्निहित संप्रदानस्यापि दातृबुद्धिस्थत्वावश्यकत्वेन असन्निहितं संप्रदानं दातृबुद्धौ वर्तते। तर्हि दातृबुद्धौ किं वर्तते? तद्विषयकं ज्ञानं वर्तते। अतएव तत्र लिखति संप्रदान ज्ञानवर्तिन्याः दान जनकतायाः संप्रदाने असन्निहिते संप्रदाने आरोपः। संप्रदान ज्ञान वर्तिन्याः दान जनकतायाः असन्निहितेपि संप्रदाने विषयेपि आरोपः भवति। अतएव लिखति दातृबुद्धिस्थत्वावश्यकत्वेन स्वज्ञान पूर्वकालत्वेन स्वज्ञान संप्रदान विषयक दातृसंवेत संप्रदान विषयकं यद् ज्ञानं तद् ज्ञान पूर्वकालिका दान क्रिया वर्तते। संप्रदान विषय ज्ञानाव्यवहितोत्तरवर्ती दान क्रिया वर्तते। दान क्रिया व्यवहित पूर्व अवश्यम अव्यवहित नियत पूर्ववर्ती संप्रदान विषयकं ज्ञानम्। अतः स्वज्ञान पूर्व कालत्वेनैव क्रियाजनकत्वम् असन्निहिते संप्रदाने आगतम्। एतावता असन्निहितेपि संप्रदाने क्रियाजनकत्वम् आगतम्। तर्हि असन्निहित संप्रदानस्यापि दातृबुद्धिस्थत्वात् आवश्यकत्वेन स्वज्ञान पूर्वकालत्वेनैव जनकत्वं क्रियाजनकत्वं बोध्यम्। एवञ्च अस्तोकं पचति इत्यादावपि फलस्यापि यथा देवदत्तस्तोकं पचति देवदत्तः पचति इत्यादौ देवदत्ते दरवाजा बंद कर दो। यथा देवदत्ते क्रियाजनकत्वं तथा स्तोकं पचति इति वाक्ये अस्तोकं किं कुत्र अन्वयः स्तोकस्य विक्लितौ। तर्हि अभेद संबंधेन स्तोकस्य विक्लितौ अन्वयः अस्तोकाभिन्नाया विक्लितिः तदनुकूल व्यापारः। यथा ओदनस्य क्रियाजनकत्वेन कारकत्वं तथा फलस्वरूपाया विक्लितिस्वरूपाया अस्तोकः वर्तते स्वरूपः तस्मिन् स्तोकेपि फलात्मके स्तोकेपि क्रियाजनकत्वं सुतरां सिद्धम्। एतावता क्रियाजनकत्वेन तस्यापि कारकत्वम् आगतम्। किंच अग्रे कथयति नागेश भट्टः घटं करोति घटम अस्मरति। घटं करोति इदानीं घटः नास्ति कथम इदानीं क्रियाजनकत्वं घटम उत्पत्समानं वर्तते। एवं घटम अस्मरति इदानीं सन्निहितः घटः नास्ति स्मरति। तर्हि कथं तावत् क्रियाजनकत्वं? तर्हि घट विषयकं ज्ञानं वर्तते। तर्हि ज्ञाने क्रियाजनकत्वं ज्ञानवर्ती यत् क्रियाजनकत्वं तद् विषयेपि आरोप्य घटं करोति घटं स्मरति इत्यादौ क्रियाजनकत्वेन कारकत्व व्यवहारः बौद्ध घटादि। अतएव कथयति बुद्धौ तावत् घटः वर्तते। बुद्धिस्थं घटम् उद्दिश्य घटं करोति बुद्धिस्थं घटं स्मरति। तर्हि बुद्धौ अस्माकं घटः वर्तते। तस्मिन् बुद्धिस्थे घटे क्रियाजनकत्वस्य सत्वात् बाहि घटेपि तत्क्रियाजनकत्वम् आरोप्यते। एतावता स्मरणादि क्रिया निष्पादकत्वेन सर्वेषां घटादीनां कारकत्वं स्तोकादीनां कारकत्वं बोध्यम्। इदानीं कारके सूत्रस्य
शेखरोक्त दिशा समग्रमपि व्याख्यानं यथा अनुभवम् अस्माभिः भवतां पुरतः उपस्थापितं मन्येऽहं सर्वेषां कृते इदं कल्याणाय भविष्यति। अतएव अत्रैव उक्त्वा सर्वान् विदुषः नमस्कृत्य अत्रैव अहं विरमामि, समापयामि। धन्यवादाः। नमस्कारः।